ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಅಮಾವಾಸ್ಯೆ. ಈ ಅಮಾವಾಸ್ಯೆಯ ನಂತರ ವೈಶಾಖ ಮಾಸ ಶುರುವಾಗ್ತದೆ. ಹಾಗಾಗಿ ಈ ಅಮಾವಾಸ್ಯೆಯನ್ನು ವೈಶಾಖ ಅಮಾವಾಸ್ಯೆ ಎಂದು ಕರೆಯುತ್ತಾರೆ. ಈ ಅಮಾವಾಸ್ಯೆಯು ಶುಕ್ರವಾರದ ದಿನ ಬಂದಿರುವುದ್ರಿಂದ ಇವತ್ತು ನಾವು ಶ್ರೀ ಗಣೇಶ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಧನ, ಸೌಭಾಗ್ಯ, ಸಮೃದ್ಧಿ ಮತ್ತು ಇಚ್ಛಿತ ನೌಕರಿ ದೊರೆಯುತ್ತದೆ. ಶಾಂತಿಯು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಪಿತೃದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಅಪಾರ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ. ದರಿದ್ರತೆ ನಾಶವಾಗುತ್ತದೆ. ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸುತ್ತಾರೆ. ಹಣ ಸಂಪಾದನೆ ಮಾಡುವ ಹೊಸ ದಾರಿಗಳು ಕಾಣಿಸುತ್ತವೆ. ಈ ಸಂಸಾರದ ಸಕಲ ಸೌಖ್ಯ, ಅಂದರೆ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಎಷ್ಟೇ ದೊಡ್ಡ ಸಂಕಷ್ಟವಿದ್ದರೂ ಈ ಮಂತ್ರ ಅದರಿಂದ ಪಾರು ಮಾಡುತ್ತದೆ. ಕೆಲಸ ಕಾರ್ಯಗಳಲ್ಲಿ ಗೆಲುವು ಸಿಗುತ್ತದೆ. ಚಿಂತಿಸಿದ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಮತ್ತು ವೈಭವದ ಜೀವನ ದೊರೆಯುತ್ತದೆ. ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ಮನೆಯಲ್ಲೇ ನೆಲೆಸಬೇಕೆಂದರೆ ಇವತ್ತು ಶ್ರೀ ಗಣೇಶ ಲಕ್ಷ್ಮಿ ದೇವರ ಜೊತೆ ನಾರಾಯಣ ದೇವರನ್ನು ಕೂಡ ಪೂಜಿಸಿ. ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಎದ್ದ ನಂತರ ತಲೆಯ ಮೇಲೆ ಸ್ನಾನ ಮಾಡಿ ಸೂರ್ಯದೇವರಿಗೆ ಜಲವನ್ನು ಅರ್ಪಿಸಿ. ನಂತರ ತುಳಸಿ ತಾಯಿಗೂ ನೀರೆರೆದು ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ. ಆಮೇಲೆ ಒಂದು ತಾಮ್ರದ ಪಾತ್ರೆಯಲ್ಲಿ ನೀರು, ಕಾಲು ಲೋಟ ಹಾಲು ಮತ್ತು ಅದಕ್ಕೆ ಸ್ವಲ್ಪ ಕಪ್ಪು ಎಳ್ಳನ್ನು ಹಾಕಿ, ದಕ್ಷಿಣ ದಿಕ್ಕಿಗೆ ಮುಖ ಮಾಡಿ, ನಿಮ್ಮ ಪಿತೃರನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಅವರಲ್ಲಿ ಪ್ರಾರ್ಥಿಸಿ ಅವರಿಗೆ ಜಲವನ್ನು ಅರ್ಪಿಸಿ. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಪಿತೃದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಇವತ್ತು ಗೋವುಗಳಿಗೆ ಆಹಾರ ತಿನ್ನಿಸಿದರೆ ಅಪಾರ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ನಿಮ್ಮ ಮನೆಯ ಬಳಿ ಗೋವುಗಳಿಲ್ಲದಿದ್ದರೆ ಬೇರೆ ಯಾವುದಾದರೂ ಪ್ರಾಣಿಗೆ ಆಹಾರವನ್ನು ಕೊಡಿ. ಇವತ್ತು ಬ್ರಾಹ್ಮಣರಿಗೆ ಅಕ್ಕಿ ಅಥವಾ ಧನವನ್ನು ದಾನ ಮಾಡಿದರೆ ಅಪಾರ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಚೈತ್ರ ಮಾಸದ ನಂತರ ಬರುವ ಮಾಸ ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ವೈಶಾಖ ಮಾಸ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸಂತೋಷ್ ಲಕ್ಷ್ಮಮ್ಮ. ಸಂತೋಷ್ ಲಕ್ಷ್ಮಮ್ಮ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವೈಶಾಖ ಮಾಸದಲ್ಲಿ ಎಷ್ಟು ಪಕ್ಷಗಳಿರುತ್ತವೆ? ಎ 1, ಬಿ 2, ಸಿ 3, ಡಿ 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವೈಶಾಖ ಅಮಾವಾಸ್ಯೆ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗಣೇಶ ಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि। दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं। तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिनि दुष्टारिष्टविनाशाय पराय परमात्मने। चिन्तितार्थप्रदस्त्वं हि सततं मोदकं प्रियं तस्य देहं च गेहं च स्वयं लक्ष्मीं न मुञ्चति।